भारभृत्कथितो योगी भारभृत्कथितो योगी भारभृत्कथितो योगी योगीशः सर्वकामदः योगीशः सर्वकामदः योगीशः सर्वकामदः आश्रमश्रमणः क्षाम आश्रमश्रमणः क्षाम आश्रमश्रमणः क्षाम सुपर्णो वायुवाहनः सुपर्णो वायुवाहनः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो धनुर्धरो धनुर्वेदो धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः दण्डो दमयिता दमः दण्डो दमयिता दमः अपराजितः सर्वसहो अपराजितः सर्वसहो अपराजितः सर्वसहो नियन्ता नियमो यमः नियन्ता नियमो यमः नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्त्ववान् सात्विकः सत्यः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः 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 अभिप्रायः प्रियार्होर्हः अभिप्रायः प्रियार्होर्हः अभिप्रायः प्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः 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 विहाय स गतिर्ज्योतिः विहाय स गतिर्ज्योतिः विहाय स गतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः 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 रविर्विरोचनः सूर्यः रविर्विरोचनः सूर्यः रविर्विरोचनः सूर्यः सविता रविलोचनः सविता रविलोचनः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता अनन्तो हुतभुग्भोक्ता अनन्तो हुतभुग्भोक्ता सुखदो नैकदोऽग्रजः सुखदो नैकदोऽग्रजः सुखदो नैकदोऽग्रजः अनिर्विण्णः सदामर्षि अनिर्विण्णः सदामर्षि अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः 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 सनातनतमः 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 कपिलः कपिरव्ययः कपिलः कपिरव्ययः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः स्वस्ति भुक् स्वस्ति दक्षिणः स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री अरौद्रः कुण्डली चक्री अरौद्रः कुण्डली चक्री विक्रम्योर्जितशासनः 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 शब्दातिगः शब्दसः शब्दातिगः शब्दसः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः शिशिरः शर्वरीकरः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो अक्रूरः पेशलो दक्षो अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः दक्षिणः क्षमिणाम्बरः दक्षिणः क्षमिणाम्बरः
विद्वत्तमो वीतभय विद्वत्तमो वीतभय विद्वत्तमो वीतभय पुण्यश्रवणकीर्तनः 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 उत्तारणो दुष्कृतिः उत्तारणो दुष्कृतिः उत्तारणो दुष्कृतिः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः पुण्यो दुःस्वप्ननाशनः पुण्यो दुःस्वप्ननाशनः वीरहारक्षणः सन्तो वीरहारक्षणः सन्तो वीरहारक्षणः सन्तो जीवनः पर्यवस्थितः जीवनः पर्यवस्थितः जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर् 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 जितमन्युर्भयापहः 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 चतुरस्रो गभीरात्मा चतुरस्रो गभीरात्मा चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः विदिशो व्यादिशो दिशः विदिशो व्यादिशो दिशः